अथ 17अधिकशततमः सर्गः। राघवस्त्वपयातेषु सर्वेष्वनुविचिन्तयन् न तत्रारोचयद्वासम् कारणैर्बहुभिस्तदा। इह मे भरतो दृष्टो मातरश्च सनागराः सा च मे स्मृतिरन्वेति तान्नित्यमनुशोचतः। स्कन्धावारनिवेशेन तेन तस्य महात्मनः हयहस्तिकरीशैश्च उपमर्दः कृतो भृशम्। तस्मादन्यत्र गच्छाम इति सञ्चिन्त्य राघवः प्रातिष्ठत स वैदेह्या लक्ष्मणेन च सङ्गतः। सोत्रेराश्रममासाद्य तम् वन्दे महायशाः तम् चापि भगवानत्रिः पुत्रवत् प्रत्यपद्यत। स्वयमातिथ्यमादिश्य सर्वमस्य सुसत्कृतम् सौमित्रिम् च महाभागम् सीताम् च समसान्त्वयत्। पत्नीम् च तमनुप्राप्ताम् वृद्धामामन्त्र्य सत्कृताम् सान्त्वयामास धर्मज्ञः सर्वभूतहिते रतः। अनसूयाम् महाभागाम् तापसीम् धर्मचारिणीम् प्रतिगृह्णीष्व वैदेहीमब्रवीदृशि सत्तमः। रामाय चक्षेताम् तापसीम् धर्मचारिणीम् 10 वर्षाण्यनावृष्ट्या दग्धे लोके निरन्तरम्। यया मूलफले सृष्टे जाह्नवी च प्रवर्तिता उग्रेण तपसा युक्ता नियमैश्चाप्यलङ्कृता। 10 वर्षसहस्राणि यया तप्तम् महत्तपः अनसूयाव्रतैस्तादप्रत्यूहाश्च निबर्हिताः। देवकार्यनिमित्तम् च यया सन्त्वरमाणया 10 रात्रम् कृता रात्रिः सेयम् मातेव ते नघा। तामिमाम् सर्वभूतानाम् नमस्कार्याम् तपस्विनीम् अभिगच्छतु वैदेही वृद्धामक्रोधनाम् सदा। एवम् ब्रुवाणन्तमृषिम् तथेत्युक्त्वा स राघवः सीतामालोक्य धर्मज्ञामिदम् वचनमब्रवीत्। राजपुत्रि श्रुतम् त्वेतन्मुनेरस्य समीरितम् श्रेयोऽर्थमात्मनः शीघ्रमभिगच्छ तपस्विनीम्। अनसूयेति या लोके कर्मभिः ख्यातिमागता ताम् शीघ्रमभिगच्छत्वमभिगम्याम् तपस्विनीम्। सीता त्वेतद्वचः श्रुत्वा राघवस्य यशस्विनी तामत्रिपत्नीम् धर्मज्ञामपि चक्राम मैथिली। शिथिलाम् वलिताम् वृद्धाम् जरापाण्डुरमूर्धजाम् सततम् वेपमानाङ्गीम् प्रमाते कदलीमिव। ताम् तु सीता महाभागामनसूयाम् पतिव्रताम् अभ्यवादयदव्यग्रा स्वन्नाम समुदाहरत्। अभिवाद्य च वैदेही तापसीम् ताम् दमान्विताम् बद्धाञ्जलिपुटा हृष्टा पर्यपृच्छदनामयम्। ततः सीताम् महाभागाम् दृष्ट्वा ताम् धर्मचारिणीम् सान्त्वयन्त्यब्रवीद्वृद्धा दिष्ट्या धर्ममवेक्षसे। त्यक्त्वा ज्ञातिजनम् सीते मानवृद्धिम् च मानिनी अवरुद्धम् वने रामम् दिष्ट्या त्वमनुगच्छसि। नगरस्थो वनस्थो वा शुभो वा यदि वा शुभः यासाम् स्त्रीणाम् प्रियो भर्ता तासाम् लोका महोदयाः। दुःशीलः कामवृत्तो वा धनैर्वा परिवर्जितः स्त्रीणामार्यस्वभावानाम् परमम् दैवतम् पतिः। नातो विशिष्टम् पश्यामि बान्धवम् विमृशन्त्यहम्। सर्वत्र योग्यम् वैदेहि तपः कृतमिवाव्ययम् न त्वेवमनुगच्छन्ति गुणदोषमसत्स्त्रियः। कामवक्तव्यहृदया भर्तृनाथाश्चरन्ति याः प्राप्नुवन्त्ययशश्चैव धर्मभ्रंशम् च मैथिली। अकार्यवशमापन्ना स्त्रियो याः खलु तद्विधाः त्वद्विधास्तु गुणैर्युक्ता दृष्टलोकपरावराः। स्त्रियः स्वर्गे चरिष्यन्ति यथा पुण्यकृतस्तथा तदेवमेतम् त्वमनुव्रता सती पतिप्रधाना समयानुवर्तिनी। भवस्वभर्तुः सह धर्मचारिणी यशश्च धर्मम् च ततः समाप्स्यसि।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 17अधिकशततमः सर्गः।